एष रेडियो नेपाल सम्प्रति समाचार श्रूयन्ताम् प्रवाचक उपेन्द्र दाहाल। सल्यान जनपदे दुरापन्नायां बसयान दुर्घटनायां मृतानां द्वादशानां एव जनानां सत्यापनं विहितमस्ति। सल्यान जनपदात् दाङ जनपदस्य तुलसीपुराय प्रस्थीयमानं बसयानं कपुरकोट ग्रामपालिकायाः पञ्चमवडा क्षेत्रवर्तिनी खारखोला स्थाने यो दुर्घटितं सद् द्वादश जना मृताः अष्टाविंशतिर्जना आहताश्च सन्ति। मृतानां द्वादशानाम् एव जनानां सत्यापनं समाप्तमिति सल्यान जनपद प्रहरी कार्यालयस्य प्रहरी प्रमुखः गोविन्द थापा अज्ञापयत्। दुर्घटनायाम् आहतानां अष्टाविंशतिर्जनानां मध्ये गभीरेण आहताः अष्टौ जना हेलिकप्टर यानेन नेपालगंज स्थानं प्रेषिताः सन्तीति प्रहरी ज्ञापयति। तीव्रगतेः कारणेन बसयानं दुर्घटितमिति प्रहरिणा अनुमितं वर्तते। वाग्मती प्रदेशस्य मुख्यमन्त्री राजेन्द्र प्रसाद पाण्डे अद्य प्रदेशसभायाः उपवेशे विश्वासस्य मतं गृह्णाति। मुख्यमन्त्रिणा पाण्डेविधेन प्रदेशसभायां विश्वासस्य मतग्रहणस्य प्रयोजनाय अद्य दिवा त्रिवादनाय प्रदेशसभायाः उपवेश आकारिक तोस्तीति प्रदेश सचिवालयो ज्ञापयति। प्रदेश सभाया सचिवालयस्य प्रवक्ता विनोद अमात्य उक्तवान् मुख्यमन्त्री मन्त्रिपरिषद कार्यालयतः विश्वासस्य मतग्रहणाय पत्रं प्राप्तमस्ति। तत्कृते आवश्यकं पूर्वकार्यं च विहितं वर्तते। एतत्पूर्वं प्राप्तस्य बहुमतस्य दलस्य रूपेण नेकपा एमाले दलस्य उपाध्यक्षया अष्टलक्ष्मी साकेन त्यागपत्र प्रदानस्य अनन्तरं पाण्डे कार्तिकस्य एकादश दिनांके मुख्यमन्त्रीपदे नियुक्ताः आसीत्। सम्प्रति नवोत्तर शत प्रदेश सदस्यायां प्रदेशसभायां बहुमताय पञ्चपञ्चाशत् जनानां आवश्यकतायां सत्यां मुख्यमन्त्रीपदे नियुक्ते समये पाण्डेविधेन नेकपा माओवादी केन्द्रस्य त्रयोविंशतिः कांग्रेस दलस्य द्वाविंशतिः एकीकृत समाजवादी दलस्य त्रयोदश जनता समाजवादी दलस्य एकश्चेति कृत्वा उनषष्टि जनानां हस्ताक्षराणि देश प्रमुखाय अर्पितानि आसन्। नेपाली कांग्रेस दलस्य केन्द्रीय कार्य समिति उपवेशा कार्तिकस्य अष्टाविंशे दिवसे बस्ता। ललितपुरस्य सानेपा स्थानस्य विवि स्मृति भवन स्थिते कांग्रेस दलस्य केन्द्रीय कार्यालये कार्तिकस्य अष्टाविंशे दिवसे दिवा एकवादने केन्द्रीय कार्य समिति उपवेशा उपवेक्षतीति दलस्य मुख्य सचिवेन कृष्ण प्रसाद पौडेलेन प्रकाशितायं विज्ञप्तौ ज्ञापितमस्ति। उपवेशे सामयिक राजनीतेः दलस्य चतुर्दश महाधिवेशनस्य च विषयेषु विमृक्षते इति विज्ञप्तौ ज्ञापितम् वर्तते। नेकपा एमाले दलेन आसन्न दशम राष्ट्रिय महाधिवेशनस्य प्रतिनिधिनां चयनाय अन्तर्गतः समितयः संगठनस्य कार्यक्षेत्रस्यानुसारेण सम्बद्ध समितिषु एव स्वच्छतया निष्पक्षरूपेण पारदर्शितया च निर्वाचनं सुनिश्चेतुं निर्दिष्टाः सन्ति। आगामिनो मार्गशीर्ष मासस्य दशम दिवसात् द्वादश दिवसं यावत् चितवन जनपदे सम्पत्स्यमानाय महाधिवेशनाय इतपूर्वं निर्धारितस्य प्रतिनिधि चयनस्य मापदण्डस्य विषये अतिरिक्तं स्पष्टीकुर्वता अध्यक्षेण केपी शर्मा ओलिना ह्य प्रकाशिते अन्तरदल चतुर्दश निर्देशने केन्द्रीय संगठन विभागेषु अभिलिखिताया सदस्यताया आधारेण प्रतिनिधय चेतव्या इत्युल्लिखितमस्ति। अस्यैव कार्तिकस्य सप्तविंशे दिवसे आराष्ट्रं भूगोलात् विशेष समितिभ्य जनसंगठनेभ्यश्च समावेशिताया आधारेण सहस्रं नवशतम् उनशतम् च महाधिवेशन प्रतिनिधिन् चेतुन् एमाले दलेन निर्दिष्टम् वर्तते। नेकपा एमाले दलस्य अध्यक्ष केपी शर्मा ओली लोकतन्त्रस्य संविधानस्य च संरक्षण पुरस्सरं राष्ट्रं समृद्धं विधातुं स्वदलं प्रतिबद्धमस्तीति भासते। एमाले दलस्य कर्णाली काष्ठमण्डप सम्पर्क समित्या ह्य काष्ठमण्डपे आयोजिते शुभकामनाया आदान प्रदाने देउसी भैलो सांस्कृतिक कार्यक्रमे च अध्यक्ष ओली एमाले दलस्यैव कारणेन राष्ट्रे नवीन संविधानं क्रियान्वितं रक्षितञ्चेति हेतोः एतस्मिन् विषये जनस्तरे चेतनां विस्तार्य आगामी निर्वाचने विजय प्राप्तित्वेन कार्याणि कर्तुं कार्यकर्तृन् निरदिशत। कार्यक्रमे अध्यक्ष ओली विभिन्नेभ्यो दलेभ्यः एमाले दलं प्रविष्टान् जनान् अभ्यर्थयत। दीपावली पर्वणः समाप्तिमनु राजधानी प्रवृत्तिषु तराई क्षेत्रस्य जनपदेषु षष्ट्यां तिथौ समायोज्यमानं छठ पर्व प्रारब्धमस्ति। काष्ठमण्डपस्य पशुपति क्षेत्रस्थितस्य गुहेश्वरी मन्दिरस्य अधोभागे बागमती नद्याः तटीय क्षेत्रे
पञ्च सप्तत्युत्तर षट्शतम् पूजा स्थलानि निर्मितानि सन्ति इति गुह्येश्वरी गौरीघाट छठ पूजा समितेः सचिवः नवल किशोर यादवः अज्ञापयत्। एवमेव कमल पोखरी नाग पोखरी प्रवृत्तेषु स्थानेष्वपि छठ पर्वणः आयोजनाय पूजा स्थलानि निर्मीयमाणानि वर्तन्ते। अस्तम गताय उदीयमानाय च सूर्याय अर्घ्यम् प्रदाय आयोज्यमानम् छठ पर्व कोजाग्रत पूर्णिमायाः अपरस्मात् दिनादेव प्रारब्धम् वर्तते। षष्ठीव्रतम् समाचर्य छठ पर्व स्थलम् प्रविश्य पूजाराधनया सूर्याय अर्घ्य प्रदायकेन जनेन कार्तिकस्य कृष्णपक्षस्य प्रतिपत्तिथितः एव लहसुन पल्लाण्डु प्रभृतीनाम् भोजन पदार्थानाम् भक्षणेन विना सात्विकावस्थायाम् व्रत समाचरणस्य परम्परा वर्तते। अस्मिन् वर्षे परश्व कार्तिकस्य चतुर्विंशे दिवसे बुधवासरे छठ पर्वणः मुख्यम् दिनमस्ति। तस्य अपरस्मिन् दिने च उदीयमानाय सूर्याय अर्घ्य प्रदानानन्तरम् छठ पर्व इदम् समाप्तिम् एति। छठ पर्वणः अवसरे परश्व कार्तिकस्य चतुर्विंशे दिवसे बुधवासरे सर्वकारेण सार्वजनिकावकाशः प्रदत्तो वर्तते। श्रमवृत्ति सामाजिक सुरक्षा मन्त्री कृष्ण कुमार श्रेष्ठ जनतायाः भावनायाः अनुसारेण विकास निर्माणस्य कार्याणि कर्तुम् आत्मनः सर्वदा प्रतिबद्धता स्थिति भासते। तनहु जनपदस्य व्यासनगरपालिकायाः प्रथमवडा क्षेत्रे ह्यः आयोजितम् कार्यक्रमम् सम्बोधयन् मन्त्री श्रेष्ठः जनताम् प्रति सदैव उत्तरदायितया कार्याणि कर्तुम् प्रतिबद्धताम् व्यक्तवान्। आराष्टम ह्य अतिरिक्तेषु त्रिचत्वारिंशदुत्तर शते जनेषु कोरोना विषाणोः संक्रमणम् पुष्टिभूतम् अस्ति। स्वास्थ्य जनसंख्या मन्त्रालयस्य अनुसारेण ह्य अतिरिक्ताः पञ्चशतम् त्रिषष्टिश्च जनाः कोरोना विषाणोः संक्रमणात् मुक्ताः वर्तन्ते। सम्प्रति कोरोना विषाणोः मुक्तानाम् जनानाम् अनुपातः प्रतिशतम् 0.77 मन्त्रालयस्य तथ्याङ्काः सन्ति। कोरोना विषाणोः संक्रमणात् ह्य 9 जनाः मृताः। एतदनु ह्यस्तनावधि कोरोना संक्रमणस्य कारणेन नेपाले मृतानाम् जनानाम् संख्या 11,448 प्राप्तास्ति। गौतम बुद्ध अन्तर्राष्ट्रिय विमानस्थलस्य यान्त्रिक परीक्षणोड्डयनम् थाइल्याण्ड देशस्य एरोथाई विमान संस्थानम् विधास्यति। नेपाल नागरिकोड्डयन प्राधिकरणेन पूर्व संविधायाः अनुरूपम् एरोथाई संस्थानाय यान्त्रिक परीक्षणोड्डयनम् विधातुम् अनुमतिः प्रदत्ता वर्तते। राष्ट्रिय गौरवस्य आयोजनायाः रूपेण विद्यमानम् रूपन्देही जनपदस्य भैरवास्थाने निर्मितम् गौतम बुद्ध अन्तर्राष्ट्रिय विमानस्थलम् यान्त्रिक परीक्षणोड्डयनाय तत्परावस्थायाम् अस्तीति प्राधिकरणस्य महानिर्देशकः राजकुमार खेत्री अज्ञापयत्। भक्तपुरे प्रहरिणा द्युतक्रीडास्थलात् 12,00,000 रूप्यकैः सहिताः 15 जनाः निगृताः सन्ति। शनिश्चरवासरस्य रात्रौ चाङ्गुनारायण नगरपालिकायाः अष्टमवडा क्षेत्रस्य सुडाल परिग्रामवर्तिनी मणिराम पुरी इत्यस्य गृहे द्युतक्रीडनावस्थायाम् प्रहरिणा इमे जना निगृताः सन्ति। प्रहरिणः अनुसारेण निगृतेषु जनेषु कतिपयः राजनैतिकदलसम्बद्धाः युवानः पत्रकाराश्च वर्तन्ते। एवमेव नेपाल प्रहरिणा 143,000 रूप्यकैश्च सहिताः चन्द्रागिरी नगरपालिकायाः 14 वडा क्षेत्रवर्तिना नैकाप स्थितस्य शंकर थापाविदस्य गृहाद् द्युतक्रीडनावस्थायाम् 16 जनाः निगृताश्च वर्तन्ते। भारतस्य चेन्नई राज्ये भीषण वर्षाणाम् कारणेन जनजीवनम् दुष्प्रभावितमस्ति। वर्षाणाम् कारणेन चतुर्णाम् जनपदानाम् विद्यालयाः महाविद्यालयाश्च पितापिताः रेलयानसेवा च स्थगितकृताः वर्तन्ते। इति समाचाराः।